श्रीः अथ द्वितीयोऽध्यायः। अथ श्रीश्रीनिवासदिव्यमङ्गलविग्रहसौन्दर्यादिवर्णनम्। देवशर्मोवाच इतोऽप्यत त्वत्पादाब्जगतसौन्दर्यमद्भुतम् स्वामिं त्वया प्रेरितश्चेत् यथामत्यनुवादये। वक्षस्थापि रमादेवी तव पादाम्बुजे स्थितम् सौन्दर्यमद्भुतं दृष्ट्वा सुन्दरी मोहिताभवत्। विस्मिता द्रष्टुकामा हि स्वस्य नेत्रद्वयं यतः अशक्यं दर्शनं मत्वा त्रिरूपा चाभवत् रमा। हर्षात् श्रीरूपिणी वामे भूरूपा दक्षिणे स्थिता दुर्गारूपाग्रभागस्था त्रिरूपा नेत्रषट्कतः पश्यन्त्यनन्यमनसा सौन्दर्याख्यरसायनं पिबन्त्यप्यन्महं नापि निवृत्ता तृष्णयाधुना। श्रीसुन्दर श्रीनिवासनाभिस्तश्चतुराननः तव पादाम्बुजे रम्ये सौन्दर्ये लग्नमानसः अष्टनेत्रयादिवारात्रं पश्यन् सौन्दर्यमद्भुतम् नालं नेत्राष्टकमिति बहुरूपी तदाभवत्। कण्ठे च कौस्तुभे नाभौ वैकुण्ठादित्रिधामसु सत्यलोके च मेर्बाधौ सर्वत्र चतुराननः। ततः पादाब्जसौन्दर्यरसं चामृतनैवेद्यं प्रीत्या पातुमहोरात्रम् आस्वाद्य सुखभोगिनः। तृष्णाशान्ताधुना नापि पादसौन्दर्यमीदृशं शय्यासनाथपत्रादिरूपी त्वत्पादसेवकः। शेषो बहुसहस्राक्षः सदान्तस्तोऽप्यचिन्तयत् अस्मत्स्वाम्यङ्घ्रिसौन्दर्यं विचित्रं सुमनोहरम् अदृष्टश्रुतपूर्वं च महागोप्यं विलक्षणं सुलक्षणं च सन्दृश्यं जगन्मोहनमोहकम्। बहूनि मम नेत्राणि समीपे सर्वदा हरेः वासश्चेष प्रसादेन त्वं भाग्यमभून्मम इति सम्भ्रमसंयुक्तः सर्वतोऽतिप्रियो हरेः नेत्रैर्बहुसहस्रैश्च लक्ष्मीपतिपदाम्बुजे। असमं चित्रसौन्दर्यं दृष्ट्वा पुनः पुनः महानन्दाम्बुधौ मग्न एवं मेने पणितदा वसाम्यहं सदैवात्र पादमूले च मत्पतेः वैकुण्ठं वा न गच्छामि त्यक्त्वा विष्णुपदाम्बुजं यस्त्वानन्दो भवेन्नित्यं पादसौन्दर्यदर्शनात् वैकुण्ठ ईदृशानन्दः कैवल्येऽपि न विद्यते। पातालमात्रं गन्तव्यं पादमूलं यतो हरेः न स्थास्यामि क्षणमपि यत्सौन्दर्यामृतं विना इति निश्चित्य नागेन्द्रः पादसौन्दर्यमोहितः यत्र यत्रेन्दिरेशस्य पादमूलं प्रवर्तते तत्र तत्र सदा पादसौन्दर्यामृतपाय्यभूत्। अतः चिन्तयदेवं हि शङ्करो लोकशङ्करः शेषस्य किमहो भाग्यं शेषागेशप्रसादजं बहुनेत्राणि त्वत्पादसौन्दर्यामृतसेवनम् एतत् द्वयं दुर्लभं मे त्रिनेत्रत्वादहो बत भाविजन्मनि शेषत्वप्राप्त्यर्थं वा महत्तपः करोमीत्यतिवैराग्यात् शम्भुः कैलासगोऽभवत्। श्रीवेङ्कटेशेन्दिरेश जिष्णुस्तव मुखाम्बुजात् जातः सहस्रनयनोऽप्येवं तव पदाम्बुजे अदृश्याश्चर्यसौन्दर्यं सम्पश्यन्नप्यहर्निशम् इत्यचिन्तयदत्यन्तं पादसौन्दर्यमोहितः अमृतस्य पुरापाने मे नाभूदीदृशं सुखम् सौन्दर्यमतिसामीप्य दोषात् सम्यं न दृश्यते इति विदुषयानन्दः किञ्चित् व्यवहिते भवेत्। अतः स्वर्गस्थो निमिषस्तावन्नेत्रैरहर्निशं वीक्षे यावदलं बुद्धिः ततो मत्स्थानमव्रजे इति स्वर्गगतस्यापि यावन्नेत्रैः श्रियः पते त्वत्तेजः पुञ्जपादाब्जसौन्दर्यामृतपायिनः
तृष्णाशान्तादुनानापि तस्मात् स्वर्गे स्थिरा स्थितिः। श्रीश ते पादसौन्दर्यं लेखानां महतामपि यदैवं दुर्लभमभूत् इतरेषां तु का कथा। विष्णो ते पादरेखाणां माहात्म्यं लोकपावनं विज्ञापनं करिष्यामि ह्यपराधं क्षमस्व मे। पादमाहात्म्यश्रोतॄणां भक्तानां भक्तवत्सल महाज्ञानतमोऽपि त्वा कृत्वा ज्ञानप्रकाशनं त्वन्मार्गदर्शनार्थाय चक्ररेखां पदेधरः। पादमाहात्म्यमन्त्राणां साङ्गवेदचतुष्टयम् इतिहासपुराणानि मन्त्रोपनिषदात्मकाः सर्वविद्या ददामीति धररेखां पदेधरः। पादमाहात्म्यध्यातॄणाम् उपद्रवकरान् खलान् दैत्यरक्षः पिशाचादीन् कूष्माण्डब्रह्मराक्षसान् सञ्चूर्णयामीति हरे गदारेखां पदेधरः। पादमाहात्म्यवक्तॄणाम् उत्तमे मन्दिरे सदा पद्मया भार्यया साकं पद्मजेन सुतेन च कुटुम्बी पद्मनाभोऽहं वसामीत्येव सूचयन् पद्मरेखां पादपद्मे पद्मे सत्वं धरन्नसि विरजामानससरो धनुष्कोटि महादहृत् गङ्गादिसर्वतीर्थानि त्वत्पादाब्जे वसन्ति सहस्रपत्रपूर्वाणि जायन्ते तेषु नित्यशः इति सूचयितुं पादे पद्मरेखां धरन्नसि पद्माहृत्पद्मसंस्थापि पादपद्मस्य मूलगा पश्यन्ति नेत्रपद्माभ्यां त्वत्सौन्दर्यमलौकिकं ध्यायन्ति च स्वहृत्पद्मे त्वन्माहात्म्यं श्रुतीरितं भजन्ति करपद्माभ्यां स्वाङ्केर्चनकरी सदा इति सूचयितुं पादे पद्मरेखां धरन्नसि पादपङ्कजमाहात्म्यं लिखित्वैव स्वहस्ततः दातॄणां वैष्णवाग्रेभ्यः महागौघाद्रिवेदनं करोमीति ज्ञापनाय वज्ररेखां पदेधरः। माहात्म्यमर्चकानां तु गजान् कामादिसंहितान् अदम्यान्तमयामीति ह्यङ्कुशाख्यां पदेधरः। श्रुत्वा दरेण सन्तुष्टान् भक्तान् ध्वजवदुच्छ्रितान् करोमीति ज्ञापनाय ध्वजरेखां पदेधरः। अभग्निरनभोहं कृन्महत्तत्त्वगुणत्रयैः क्रमाद् दशगुणैरण्डम् आवृतं परमाद्भुतं यन्नगाग्राद्विनिर्भिन्नं त्वत्पादं को नु वर्णयेत् शेषो महत्तपस्तप्त्वा त्वामाराध्य जगत्पतिं त्वत् प्रसादान् महाभाग्यं यद्यप्यापसु दुर्लभं शय्यासनं पादुके च ह्यातपत्रमभूत्तव तत्सुखं तुरमा दृष्ट्वा मेने शेषैकभाजनम् अहमेवानुभोक्ष्यामि मत्पते रङ्गसङ्गजम् आतपत्रेण यत्प्राप्यं पादुकाभ्यां च यत्सुखं सर्वं भाग्यं ममैव स्यात् इति वक्षस्थितापि सा वैकुण्ठादिषु लोकेषु चतुर्दशसु वै तथा ब्रह्माण्डान्तर्बहिश्चापि सर्वहृत्कमलेष्वपि संस्थितो भगवान् यत्र वसेऽहं तत्र तत्र हि क्रीडावनमभून्मन्दवायुगन्धादिरञ्जितं मल्लिका केतकी जाति चम्पका कुसुमान्वितं खर्जूरपनसद्राक्षा कदली नारिकेलकैः बदरी मातुलङ्कैश्च कपित्तैश्चूतदाडिमैः जम्बूजम्बीरक्रमुकप्रमुखैः फलदायकैः पारिजातैः कल्पवृक्षैः अत्यन्तफलदायकैः श्रीचन्दनेक्षुमन्दारैः सङ्कुलं मधुकादिभिः तस्मिन् सरस्वच्छनीरं स्वर्णसोपानमण्डितं नवरत्नाभकमलैः सुवर्णाभकुशेषैः पीतवर्णैरुत्पलैश्च रक्तनीलोत्पलाञ्छितं मीनकच्छपहंसाढ्यं मत्तषट्पदनादिदम् तत्र रत्नमयं क्रीडामण्डपं चापभद्रमा दिव्यरत्नमयं तेजः पुञ्जपीठमभून्मुदा तत्र त्वामर्चयन्त्यम्बा षोडशैरुपचारकैः पायसान्नं व्यञ्जनादि पञ्चभक्ष्यामृतानि च
जीवनानि पवित्राणि नानारुचिकराणि च आर्द्रकादीनि मूलानि स्वादूदं स्वर्णपात्रके नित्यतृप्ताय अर्पयन्ति पूर्णकामाय चादरात् ईराङ्कसर्वसाराय सर्वसारात्मिका स्वयम् अतात्मानं कल्पयन्ति डोलामञ्चं मनोहरं सुवर्णशृङ्खलालम्बं सुविशालं सुलक्षणं प्रवाळपादसंयुक्तं सुवज्रफलकैर्वृतम् ओतप्रोते स्वर्णपट्टैः माणिक्यस्तबकावृतं जाम्बूनदवितानाढ्यं मुक्तास्तबकरञ्जितं भूरूपाभूत् स्वयं शय्या श्रीरूपा सोपबर्हणं दुर्गाभूत् पादसेवार्थं ताम्बूलं भोगसाधनं सुवर्णदण्डव्यजनं विद्युदावे सुचामरे वैडूर्यस्तबकच्छत्रं पादुके रत्नपेटके सर्वराजोपचाराणि राजचिह्नानि यानि च सर्वाण्यभूत् रमादेवी देवायानन्ततेजसे भोग्यवस्तुस्वरूपेण तव सेवाभिलाषिणी महानन्दाम्बुदौ मग्ना रमते सा रमा त्वया रमसे रमयैव त्वं वैकुण्ठादिषु धामसु प्रत्येकावरणस्थैश्च मूर्तिभिः ब्रह्मपूर्वकैः त्रिदशैर्दशदिक्पालैः सेवितः परमासने श्रीनिवासरमानाथ त्वन्नाभ्यब्जे चतुर्मुखं गिरीशमन्तःकरणे ह्यङ्गेष्विन्द्रादिदेवताः ऋष्यादींश्च यथावत् त्वं सर्वजैवांश्चतुर्विधान् सृष्ट्वा तेष्वन्तराविश्य बहिस्थित्वासि बालकः अत्यन्तभिन्नस्तैः सर्वैः पृथग्जीवजडात्मकैः पारतन्त्र्यादिदोषोज्ञः स्वातन्त्र्यादिगुणोर्जितः निरपेक्षो नित्यतृप्तः पूर्णकामस्त्वमार्द्रहृत् सत्यकृत् सत्यसङ्कल्पो मा ब्रह्मेशेन्द्रवन्दितः सर्वेषां प्रेरकस्त्वं हि मुक्ता मुक्तनियामकः अघट्यघटने सक्तो ह्यगण्यगुणमण्डितः अचिन्त्याश्चर्यचर्यस्त्वं ब्रह्माण्डतर्बहिस्थितः अणोरणीयान् महतो महीयान् सर्वगो समः सर्वाधार सर्वसाक्षी सर्वापेक्षोऽतु सुन्दरः सर्वोत्तमश्च सर्वज्ञः सर्वस्वामी च सर्वदः सर्वशक्तो ज्ञेयचर्यो व्यक्तो व्यक्तः सनातनः शेषो शेषश्च निर्लिप्तो ब्रह्मण्यः शाश्वतः शुभः चतुर्व्ययैः सदाहीनः चतुर्धर्मप्रदर्शकः चतुःपुमर्थदाता च चतुर्मोक्षप्रदश्रुतः अदाक्षजो अपराकृस्त्वम् अनन्तमहिमा तव मूलरूपी ह्यनन्तस्त्वम् अवतारास्तथाविधाः नामधेयान्यनन्तानि ज्ञानानन्दादयो गुणाः अनन्तवेदवेद्यस्तैः अवेद्योऽनन्तसौख्यदः अहो भाग्यं रमेश त्वत्पदाम्बुजे निविष्टमनसां सौख्यं इहामुत्राभिवर्धते तव प्रसादलेशस्य लेशलेशातिलेशतः लवमात्रं यैस्तु लब्धं तैरलभ्यं न किञ्चन चरित्राण्यतिचित्राणि महान्तेषु बहून्यपि तव नानावतारेषु दर्शयस्यनुवर्तिनां कीटोऽपि त्वत्दयालेशात् साम्राज्यमनुभुक्तवान् त्वत्पादपद्मसम्पर्कलेशलेशातिलेशतः दृशत् दिव्याङ्गनाभूतिचेतनानां तु किं ब्रुवे अत एवार्जुने सूतः बलेश्चत्वारपोऽप्यभूः इन्द्रे त्वं दययाचैलां बलिं याचितवानसि गजेन्द्ररक्षणे दूतान् द्वारपान् प्राप्यनादिशन् अन्वदामः स्वयं शीघ्रं क्षुद्रनग्रमुमुक्षया वैकुण्ठं वा परित्यक्ष्येन भक्तांस्त्यक्तुमुत्सहे मेति प्रिया हि मद्भक्ता इति सङ्कल्पवानसि कामधेनुः कल्पवृक्षः चिन्तामणिरिति त्रयं वेङ्कटेश त्वमेवासि शेषागे सर्वदानतः ददाति कामानन्नादीन् मणिर्धेनुश्च पादपः न चापवर्गं स्वर्गं वा तेषां शक्तिश्च तादृशी यदि त्वं सुप्रसन्नोऽसि सर्वार्थान् सम्प्रदास्यसि जात्यन्त
अन्धानां च चक्षुंषि राति त्वन्मूर्तिर्दर्शनं बधिराणां च श्रोत्राणि त्वत्कथाश्रवणं परं जडं मूकं च वाचालं करोष्यत्ययनान्वितं मन्दबुद्धिं प्राज्ञतमं साङ्ख्ययोगसमाधिगम् अकरस्य करौ दत्वा करोषि तव पूजकम् अपदस्य पदे दत्वा त्वत् तीर्थक्षेत्रगामिनं यद्यद्दुःखं भवेद्भक्ते तत्तत् सद्यो हरिष्यसि कुब्जत्वं कुष्ठतां नानारोगानप्यविचारिकान् हृत्वा ददास्यङ्गदार्ढ्यं सौन्दर्यं त्वद्दयाद्भुता श्रीनिवास बहुक्त्या किं भक्त सर्वार्थिनाशने सर्वार्थपूरणे चापि त्वत् समौण्डेन कुत्रचित् प्रसन्नो नीलमेघस्त्वं श्रीभूविद्युत्समन्वितः हृद्व्योमकस्त्रितापग्नो भक्तसर्वेष्टवार्षुकः अभीष्टाष्टमवारासौ निमज्जोन्मज्जितं निजम् आनन्दाष्टमसुद्वीपे संस्थापयसि चादरात् सर्वसौख्यं ददास्यत्र स्वर्मुक्त्यानन्दवर्धनः इति श्रीमदादित्यपुराणे श्रीवेङ्कटेशमाहात्म्ये भगवद्गुणकथानुवर्णनं नाम द्वितीयोऽध्यायः।